श्रीविष्णु महिन्मः स्तोत्रम्। महिन्मस्ते पारं विधिहर फणीन्द्र प्रभृतयो विदुर्नाद्याप्यज्ञ चलमतिरहं नातुनु कथं विजानीयाबद्धा नलिनन नयनात्मीयवचसो विशुद्ध्यै वक्ष्यामीषदपि तु तथापि स्वमतितः यदाहुर्ब्रह्मैके पुरुषमितरे कर्म च परे बुद्धं चान्ये शिवमपि च दातारमपरे तथा शक्तिं केचित् गणपतिमुतार्कं च सुधियो मतीनां वै भेदात् त्वमसि तदशेषं मम मतिः शिवः पादाम्बस्ते शिरसि धृतवानादरयुतं तथा शक्तिश्वासो तव तनुजते जोमयतनुः दिनेशं चैवामुं तव नयनमूचुस्तु निगमा स्वदन्त्यः को ध्येयो जगति किल देवो वद विभो क्वचिन्मत्स्यः कूर्मः क्वचिदपि वराहो नरहरिः क्वचित् स्खर्वो रामो दशरथसुतो नन्दतनयः क्वचिद्वुन्दः कल्किर्विहरसि कुमारापहतये स्वतन्त्रोजो नित्यो विभुरपि तवा क्रीडनमिदम् ह्यतान्मायेनोक्तं स्तवनवरमाकर्ण्यविधिना धृतं मात्स्यं धृत्वा वपुरज शङ्कासुरमतो क्षयं नीत्वा मृत्योर्निगमनगुणमृत्युत्यजलधेरशेषं संगुप्तं जगदपि च वैदेकशरणं निमज्जन्तं वादौ नगवरमुपलाक्यो सहसा हितातं देवानां कमटवपुषा विश्वगहनं पयोराशिं पृष्ठे तमजितसलीलं धृतवतो जगद्वातुस्ते भूत् किमु सुलभभाराय गिरिकः हिरण्याचाः चोणीमभिषदसुरो नक्रनिलयं समादायामर्तैः कमलजमुखैरम्बरगतैः स्तुते नानान्तान् मन्त्रचिरमति भाति स्म विधृता त्वया दंष्ट्राङ्ग्रे साववनिरखिला कुन्दक इव हरिः क्वासीत्युक्ते धनुजपतिना पूर्य निखिलं जगन्नाथैः स्तम्भान् नरहरि शरीरेण करजैः समुत्पत्त्या शूरा वसुरवरमाधारितवत स्तवाख्याता भूमाकितु जगति नो सर्वगतता विलोक्याजं द्वार्गं कपटलघुकायं सुररिपु निषिद्धोऽपि प्रादादसुरगुरुणां मीत्यमखिलं प्रसन्नस्तद्भक्त्या त्यजसि किल नाद्यापि भवनं बलेर्भक्तादीन्यं तव विदितमेवामरपते समादावासक्तं नृपतितनयैर्वीक्ष्य पितरं हतं बाणैर्रोषात् गुरुतर उपादाय परशुं विना क्षत्रं विष्णु चिचितलमशेषं कृतवसो स कृत्किं भूभारोद्वरणपटुता तेन विदिता समाराध्यो मेषं त्रिभुवनमिदं वासवमुखं वशे चक्रे चक्रेन् नगयदनीशं जगदिदं गतोऽसौ लङ्केश स्वचिरमतते बाणविषयं न केनाप्तं त्वत्तः फलमभिनयस्यासुररिपो क्वचिद्दिव्यं शौर्यं क्वचिदपि रणे का पुरुषतमा क्वचित् गीताज्ञानं क्वचिदपि परस्त्रीविहरणं क्वचित् मृत्साशित्वं क्वचिदपि च वैकुण्ठविभव चरित्रं ते नूनं शरणद विमोहाय कुधियां न हिंस्यादित्येत् भुवमविततं वाक्यमबुधैर्रथाग्रीशोमीयं पशुमिति तु विप्रैर्निगदितं तवैतन्नास्थाने सुरगणविमोहाय गततः समृद्धिर्नीचानां नयकर्हि दुःखाय जगतः विभागे वर्णानां निगमनिचये चावनितले विलुप्ते सञ्जातो द्विजवरगृहे शम्बलपुरे समारुह्याश्वं स्वं लसदशिखरो म्लेच्छनिकरा निहन्तास्युन्मात्तान् किल कलियुगान्ते युगपते गभीरे कासारे जलचरवराकृष्टचरणो रणे शक्तो मज्जन्न भयत जले चिन्तयदसौ यदा नागेन्द्रस्त्वां सपदि पदपाशादपगतो गतस्वर्गं स्थानं भवति विपदां ते किमु जनः सुतैः पृष्टो वेद्याः प्रतिवचनदाने प्रभुरसा वतात् मन्यात्मानं शरणमगमत्व
त्वां त्रिजगतां ततस्ते स्थातङ्का युरतमृदं हंसवपुषा त्वया ते सार्वज्ञं प्रतितममरेशेह किमु नो समाविद्वो मातुर्वचनविशिखैराशो विपनं तपश्चक्रे गत्वा तव परमतोषाय परमं ध्रुवो लेभे दिव्यं पदमचलमल्पेऽपि वयसि किमस्यस्मिन् लोके त्वयि वरदतुष्टे दुरधिगं वृकाद्भीतस्तूर्णं स्वजनभयभित्वा पशुपतिः भ्रमन् लोकान् सर्वान् चरणमुपयातो तदनुजः स्वयं भस्मीभूतस्तव वचनभङ्गोद्गतमतिः रमेशाहो माया तव दुरनुमेया किल जनैः ह्यतं दैत्यैर्दृष्टा अमृतघटमजत्यैस्तु नयतः कटाक्षैः सम्मोहं युवतिपरवेशेन दितिजान् समग्रं पीयूषं सुभगसुरपूगाय ददतः समस्यापि प्रायस्तव कलुहि भृत्येष्वभिरतिः समाकृष्टा दुष्टैर्द्रुपद तनया लब्धशरणा सभायां सर्वात्मस्तव चरणमुच्चैरुपगता समक्षं सर्वेषामभवदचिरं चिरनिचयः स्मृतेस्मे साफल्यं नयनविषयं नो किमु सताम् वदन्त्येके स्थानं तव वरद वैकुण्ठमपरे गवां लोकं फनिनिलयपातालमितरे तथा नेक्षीरोदं हृदयनलिनं चापि तु सतां न मन्ये तत्स्थानं त्वहमिह च यत्रासि न विभो शिवोऽहं रुद्राणामहममरराजो दिविशदां मुनीनां व्यासोऽहं सुरवरसमुद्रोऽस्मि सरसां कुबेरो यक्षाणामिति तव वचो मन्दमतये न जाने तज्जातं जगति ननु ఎన్నాసి భగవన్ శిరో నాకో నేత్రో శశిదిన కరావంబురమురో దిశ శ్రోత్రే వాణి నిగమనికరస్తే కటిరిలా అకూపారో వస్తిశ్చరణమపి పాతాళమితి వై స్వరూపం తే జ్ఞాత్వా నృతనుమవజానంతి హృదయః శరీరం వైకుంఠం హృదయనలినం వాససదనం మనోవృత్తిస్తార్చో మతిర్యమతో సాగరసుత విహారస్తే వస్తాత్రితయమసవః పార్షదగణో न पश्यत्याज्ञा त्वमिह बहिरहो याति जनता सुघोरं कान्तारं विशति च तटाकं सुगहनं ततोत्तुङ्गं शृङ्गं सपदि च समारोहति गिरेः प्रसूनार्थं चेतोऽम्बुजममलमेकं त्वयि विभो समप्यार्जज्ञस्तूर्णं बत न च सुखं विन्दन्ति जनः कृतैकान्तावासा विगतिनिखिलाशाः शमपरा जितश्वासोच्छ्वासा श्रुटितभवपाशाः सुयमिनः परं ज्योतिः पश्यन्त्यनग यदि पश्यन्तु मम तु श्लिष्टाशिष्टं भूयन्नयनविषयं ते किल वपुः गदा कदा गङ्गोत्तुङ्गामलतरतरङ्गाश्च पुलिने वसन्नाशा पाशा दकिलकलदाशादपगतः अये लक्ष्मीकान्ताम्बुजनयन तातामरपते प्रसीदेत्याजलपन्नमरवर नेष्यामि समयम् कदा शृङ्गैः स्वीते मुनिगणपरिते हेमनगे द्रुमावीते शीते सुरमधुरगीते प्रतिवसन् क्वचिद्ध्यानासक्तो विषयसुविरक्तो भवहरं समरंस्ते पदाब्जं जनिहर समेष्यामि विलयं सुधापानं ज्ञानं च विपुलदानं न निगमो न योगो न च निखिलभोगो परमणं जपो नो तीर्थं व्रतमिह न चोग्रं त्वयि तपो विना भक्तिं तेलं भवभयविनाशाय मधुहन् नमः सर्वेष्टाय श्रुतिशिखरदृष्टाय च नमोः नमः संलिष्टाय त्रिभुवननिविष्टाय च नमः नमो विस्पष्टाय प्रणवपरिमुष्टाय च नमो नमस्ते सर्वात्मन् पुनरपि पुनस्ते मम नमः घनान् कच्चिदृष्टेर्गणननि पुनस्तूर्णमवने तथा शेषान् पांसूनमित कलयेच्छापि तु जनः नमः पिण्डीकुर्याद चिरमपि तेच्छर्मवदिदं तथापीशा नस्ते कलयुतुमलं नाकिल गुणान् क्व माहात्म्यं सीमोञ्जितमविश्यं वेदवचसां विभो ते मे चेतः क्व च विविधता पाहतमिदं मयेदं यत्किञ्चित् गतितमत बाल्येन तु गिरो गृहानैतच्चाद्वार्पितमिह न हेयं हि महताम् इति हरिस्तवनं सुमनोहरं परमहंसजनेन समीरितं सुगमसुन्दरसारपदास्पदं तदितमस्तु हरेरनिशं मुदे गदारताङ्गभुज कम्बुधारिणो
रमासमाश्लिष्टतनोस्तनोतु नः बिलेशयाधीशशरीरशायिनः शिवं स्तवोजस्रमयं परं हरेः पठेति मम यस्तु नरः परं स्तवं समाहितोर्गौगणप्रपञ्चनं स विन्दते त्राखिलभोगसम्पदो महीयते विष्णुपदे ततो ध्रुवम् इति श्रीमत्परमहंस स्वामी ब्रह्मानन्दविरचितं श्रीविष्णुमहिम्नस्तोत्रम्।